प्रार्थनया अस्य वर्गस्य प्रारम्भं कुर्मः। सरस्वती वन्दना। एकनिमिषम् अहं शेर् करोमि। म्यूट् भूत्वा सर्वे अपि गायन्तु। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। शुक्लां ब्रह्मविचारसारपरमाम् आज्ञाजगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। सर्वेषाम् अस्मिन् वर्गे स्वागतम्। गतवर्गद्वये अस्माभिः शत्रन्तानाम् अध्ययनं कृतम्। किञ्चित् पुनस्मारणं कृत्वा अग्रे गन्तुम् इच्छामि। ये वक्तुं शक्नुवन्ति ते कृपया वदेयुः। शत्रुप्रत्ययः कुत्र प्रयुज्यते? कोऽपि वदति वा? शत्रुप्रत्ययः समानसमये कार्यद्वयं भवति चेत् तस्मिन् समये शत्रुप्रत्ययः। कार्यं द्वयं भवति, तत्र तु त्वा प्रत्यये अपि भवति। एकस्मिन् समये द्वौ कार्यं भवनीयः। अस्तु, उत्तमम्। एकम् उदाहरणं ददामि। रामः गच्छति, जनकः रामं दृष्टवान्। अत्र क्रिया एका क्रिया वर्तमानकाले भवति, एका क्रिया भूतकाले भवति। अतः कथं वक्तुं शक्नुमः वयं? तस्मिन् समये या क्रिया प्रचलन्ती अस्ति, यस्मिन् समये गच्छन् क्रिया आरब्धा। वदतु। जनकः दृष्टवान्। तत्र शत्रुप्रत्यय न भवति। गच्छन् रामं रथः दृष्टवान्। गच्छन्तं रामं जनकः दृष्टवान् इति भवेत्। So what I wanted to say is, when the second kriya is happening, the first kriya was already happening. Ramah gachan asti, Janakah Ramam pashyati. So he was going when his father saw him. So gachantam Ramam Janakah pashyati. Clear? अवगन्तुं शक्नुवन्ति वा? वयं जानीमः, साधारणरूपेण व्याकरणे प्रकृतिप्रत्ययोः मेलनेन पदं भवति। वयं पूर्वम् अपि पठितवन्तः। अत्र शत्रुशानच् प्रत्ययानां विषये अध्ययनं कुर्मः। अयं प्रत्ययः वा इमे प्रत्ययाः षित् प्रत्ययाः सन्ति। षित् प्रत्ययः शकारस्य इति संज्ञा भवति। ये किञ्चित् व्याकरणं पठन्ति ते जानीयुः। सार्वधातुक प्रत्ययाः एते भवन्ति। तिङ्क्षित् सार्वधातुकम् अनेन सूत्रेण एतौ
सार्वधातुकौ प्रत्ययौ स्तः। शकारस्य इत संज्ञा भूत्वा शत्रुप्रत्ययस्य, शकारस्य ऋकारस्य च इत संज्ञा भूत्वा अत् इति अवशिष्यते। तर्हि वदा वयम् एकं धातु स्वीकुर्मः, पठ इति धातु स्वीकुर्मः, तेन सह वयं शप् इति विकरण प्रत्यय योजयामः। यथा मया पूर्वम् उक्तं, यदा सार्वधातुक प्रत्ययाः सन्ति वा तिङन्ताः कृदन्ताः, तेन सह ये ये कार्याणि कर्तव्यानि सन्ति ते कार्याणि निश्चयेन करणीयानि। So at the same way we are using to derive a lakara, in the same way we have to use this krut pratyaya to derive a krudanta. For example, what I have told is pat dhatu, bhavadikanasya dhatu, tasya vikarana shap iti prakarana vikarana pratyaya, ti iti vayam pratyaya swikurmaha, tiptaschi सिप्तस्थ तिंग प्रत्ययः, प्रथम पुरुष एक वचन। पठति इति पठ शप्ति, पठति इति रूपं सिद्ध्यति। पठ इति धातुना सह यदा वयं शत्रु प्रत्यय योजयामः चेत् पठ शप अत् इति भवति। पठत् इति रूपं सिद्ध्यति। प्रातिपदिकं, कृदन्ताः प्रातिपदिकाः सन्ति। सर्वत्र यदा वयं कृत् प्रत्यय योजयामः धातुना सह, तर्हि प्रातिपदिकस्य निर्माणं भवति। प्रातिपदिकस्य तस्य प्रयोगः तावत् पर्यन्तं वयं न कर्तुं शक्नुमः यावत् पर्यन्तं सः पदं न भवति। तर्हि पदं कथं भवेत्? सुप् प्रत्ययस्य योजनेन सुप्तिगन्तं पदम्। अनेन सूत्रेण सुप् प्रत्ययान्त शब्दाः तिङ् प्रत्ययान्त शब्दाः पदम् इति कथ्यन्ते। तर्हि अद्य वयं भवत् इति शब्दस्य वा पठत् इति शब्दस्य निर्माणं कृतम्। भवत् इति शब्दस्य तकारान्त प्रातिपदिकं निर्मितम्। तथा सामान्यरूपेण जगत् इति ये विभक्ति जानन्ति, जगत् शब्दवत् वा भवत् शब्दवत्, अत्र भवत् शब्दवत् रूपं भवति, तकारान्त भवत् शब्दवत्। तर्हि पुल्लिङ्गे कः भवति? भवान्, भवन्तौ, भवन्तः, पुल्लिङ्ग प्रथमविभक्तौ। तद्वदेव अत्रापि पठन्, पठन्तौ, पठन्तः इति रूपं भवति। अवगच्छन्ति सर्वे? शङ्का अस्ति चेत् कृपया पृच्छन्तु। हाँ, पृच्छतु कामिनी भगिनी, संदेह अस्ति वा? भगवान शब्द के दो अर्थ निकलेंगे न, एक तो भगवान यानी आप और दूसरा भगवान यानी वो भवंती क्रियापद का चालू वर्तमान काल, ऐसा होगा? नहीं। अब समझिए, भगवान शब्द के दो अर्थ नहीं है। भवत मैंने रूप इसीलिए कहा कि वो तकारांत पुल्लिंग शब्द है, उसी के हिसाब से चलेगा। मतलब आप पठत शब्द लेते हैं तो पठन, पठन्तौ, पठन्तः ये रूप सिद्धि चलेंगे। जैसे भवान, भवन्तौ, भवन्तः, बाकी सब एक होगा। पठन्तम, पठता, पठते, पठतः, पठतः, पठति, हे, पठन् इति रूपाणि भवन्ति। अच्छा, भवती का भवन ही होगा ना, भवती क्रियापद का। हाँ, वो ह्रस्व इकारांत शब्द है भवति। मला सारखी तिला सांग, माझा क्लास आहे। अस्तु, सर्वे म्यूट भवन्तु कृपया। भवति शब्द जो है भू धातु का है, लट लकार प्रथम पुरुष एक वचन। भवति शब्द ह्रस्व इकारांत आपको क्रियापद मिलेगा, वो क्रियापद है। और ये है नाम पद भवति, सुपंत पद, जिसमें सुप प्रत्यय का योग किया हुआ है। सो आपको तो देखना पड़ेगा कि भाई ये भवति रामः भवति वा रामः वैद्य भवितुम इच्छति वा रामः वैद्य भवति। तो ये आपको देखना पड़ेगा संदर्भ के साथ कि भवति शब्द जो लिया हुआ है वो
नाम पद में है या फिर सप्तमी विभक्ति है या फिर क्रियापद है। ठीक है, अस्तु। तर्हि कथं शत्र प्रत्ययस्य प्रयोगं वयं कुर्मः? पठ अत् शत्र, तर्हि पठत् इति रूपं भवति प्रातिपदिकम्। पठन् पठन्तौ पठन्तः। सामान्य रूपेण वयं किं कुर्मः? धातुना य बहुवचन रूपम् अस्ति, पठन्ति, अत्र प्रथम पुरुष बहुवचन रूपं पठन्ति, तस्मात् वयं इ इति निष्कासयामः। पठन् इति सिद्ध्यति, अवशिष्यते। वयं तं स्वीकृत्य एव वयं तस्य उपयोगः कर्तुं शक्नुमः। यथा कुर्वन्ति इति कृ धातुना कुर्वन्ति इति रूपं भवति। कुर्वन् इति कुर्वत् इति प्रातिपदिकं भवेत् सर्वदा। कुर्वन् इति पुल्लिंग प्रथमा विभक्तौ एकवचने रूपं भवति। कुर्वन्, कुर्वन्तौ, कुर्वन्तः। समानरीत्या धातु उभयपदी अपि अस्ति चेत् आत्मनेपदी रूपाणि अपि प्राप्नुवन्ति। कुरुते, कुर्वाते, कुर्वते, अतः शानच् प्रत्यय अपि भवितुं शक्यते। तर्हि कुर्वाण इति अपि भवति। कुर्वाणः, कुर्वाणा, कुर्वाणम्। तर्हि वयं किं दृष्टवन्तः? ये धातवः आत्मनेपदी प्रत्ययः प्राप्नुवन्ति तेभ्यः शानच् प्रत्ययः भवति। ये धातवः परस्मैपदिनः प्रत्ययः प्राप्नुवन्ति ते शत्रु प्रत्ययः प्राप्नुवन्ति। अस्तु, एतावत् पर्यन्तं कापि शङ्का अस्ति वा? So last what you said, last part, please repeat the last part, I didn't understand. हाँ, ये धातवः परस्मैपदी प्रत्ययः प्राप्नुवन्ति ते शत्रु प्रत्यय प्राप्नुवन्ति। जो प्रत्यय, जो धातु है वो जिसमें परस्मैपदी प्रत्यय लगते हैं, जैसे पठति, गच्छति, वो शत्रु प्रत्यय इसमें मिलता है। और जो आत्मनेपदी धातु है, जैसे वंदते, भाषते, शंकते, उसमें शानच् प्रत्यय लगता है। मैंने ये क्यों कहा कि सिर्फ जिसको लगता है, मैंने ये नहीं कहा कि धातु पाठ उठाइए और देखिए कि इसमें आत्मनेपदी कौन सा है, मैंने वो नहीं कहा, वो तो है ही। अपार्ट फ्रॉम दैट व्हाट, ये धातवः उभयपदिनः सन्ति, तेभ्यः अपि शत्रशानचयोः उपयोगः भवति। यथा मया कृ धातुना उदाहरणं मया दत्तं, करोति अपि भवति, कुरुते अपि भवति खलु। समानरीत्या यदा वयं निच् प्रत्ययस्य योगं कुर्मः तर्हि धातु उभयपदी भवति। निच् प्रत्यये जाते सति पठ धातु पाठि इति भवति। पाठयति, पाठयते रूपद्वयं भवति। अतः तेभ्यः शानच् अपि भवति, शत्रपि अपि भवति। क्षमां कृत्वा वदतु। બંને થશે એટલે બધાની પ્રત્યયમાં આત્મનેપદ सर्वे निजन्ताः उभयपदिनः सन्ति। अच्छा, वयं न जानीमः। चिन्ता नास्ति, तस्मात् कारणमेव अहम् आगच्छामि खलु। तर्हि शत्रुप्रत्ययस्य कश्चित् अभ्यासं वयं कुर्मः। कथम् अस्य प्रयोगः वाक्ये करणीयम् इति वयं पश्यामः। यदा वाक्यद्वयम् अस्ति, वयं योक्तुम् इच्छामः। यदा एकम् उदाहरणम् अहं दर्शयामि। व्याघ्राः हरिणं पश्यन्ति। व्याघ्राः हरिणं पश्यन्ति, शीघ्रं धावन्ति। वा अन्यत् अपि कर्तुं शक्नुमः। हरिणः
व्याघ्रान् पश्यन्ति शीघ्रं धावन्ति। अस्मिन् वाक्ये वाक्यद्वये कथम् अस्य प्रयोगः भवति? We are trying to connect two sentences, right? So, व्याघ्राः हरिणं पश्यन्तः धावन्ति। उत्तमम्। व्याघ्राः हरिणं पश्यन्तः धावन्ति इति। उत्तमम्। अन्य कोऽपि प्रयत्नं कर्तुम् इच्छति वा? अर्चकाः मन्त्रं वदन्ति अर्चनां कुर्वन्ति। अर्चकः मन्त्रं वदन् पूजां कुर्वन्ति। अर्चकाः अस्ति, अर्चकाः बहुवचने वदन् स्यात्। कुर्वन्ति। मनसि आनयतु मनसि आनयतु। मन्त्रं वदन्ति अर्चनां कुर्वन्ति। मन्त्रं वदन्ति अर्चनां। कस्याः क्रियायाः सातत्यम् अस्मिन् वाक्ये अस्ति? वयम् अस्माकं विवक्षा का इति अस्माभिः द्रष्टव्यम्। अत्र मन्त्रवदनस्य क्रियायाः सातत्यं कर्तुम् इच्छामः वा अर्चना इति क्रियायाः सातत्यं वयं कर्तुम् इच्छामः? What is our vivaksha? So, Archakaha or the devotee is uttering or speaking shlokas and doing the puja. And it can be other way around also. Yeah, yes, that is what I said. Asmakam vivaksha ka iti. On which subject we want to pinpoint it, to press the particular thing, right? The Archana kurvanti iti तस्मिन् इति इम्पोर्टेण्ट् अस्ति चेत् वयम् अर्चना कुर्वन्तः मन्त्रं वदन्ति इति कर्तुं शक्नुमः। अर्चनां नहीं आवे, अर्चनां। हाँ, मैं एज कीधु अर्चनां कुर्वन्तः मन्त्रं वदन्ति वा मन्त्राणि वदन्ति। महोदय, why कुर्वन्तः? Why not कुर्वन्? अर्चकाः बहुवचने अस्ति खलु। ओके, भवान् ओके, भवन्तौ भवन्तः कुर्वन्तः कुर्वन् कुर्वन्तौ कुर्वन्तः। अस्तु, इदानीं तर्हि अस्मिन् वाक्ये कोऽपि सन्देहः नास्ति इति मन्ये। अर्चकाः मन्त्रं वदन्तः अर्चनां कुर्वन्ति। So both are in the present tense, right? Now next one. धीवराः जालं प्रसारयन्ति गीतं गायन्ति। धीवराः जालं प्रसारयन्ति गीतं गायन्ति। Who will try? धीवराः जालं प्रसारयन्ति गीतं गायन्ति। धीवराः जालं प्रसारयन्तः गीतं गायन्ति। उत्तमं। प्रसारयन्तः गीतं गायन्ति। उत्तमं। बालकाः आसन्दे उपविशन्ति पुस्तकं स्वीकुर्वन्ति। बालकाः निश्चयेन वदतु। हस्तम् उन्नीत्वा उन्नयन् वदतु। बालकाः आसन्दे उपविशन्ति पुस्तकं स्वीकुर्वन्ति। बालकाः आसन्दे उपविशवन्तः पुस्तकं स्वीकुर्वन्ति। उपविशवन्तः न, पुनः एकवारं। भवान् भवन्तौ भवन्तः। बहुवचने किं भवति? बहुवचन रूपं मया पुनः उक्तं खलु, उपविशन्ति इति। तस्मात् इति इति शब्दस्य वर्णस्य निष्कासनं करोतु। उपविशन्तः। उपविशन्तः। बालकाः आसन्दे उपविशन्तः पुस्तकं स्वीकुर्वन्ति। अवगच्छन्ति वा? अस्तु। तरुणाः धनं सम्पादयन्ति आनन्दम् अनुभवन्ति। सीमा भगिनी।
तरुणाः धनं सम्पादयन् आनन्दम् अनुभवन्ति। पुनः एकवारं ध्यानेन शृण्वन्तु। अ, तरुणाः धनं सम्पादयन्ति आनन्दम् अनुभवन्ति। कस्मिन् वचने अस्ति? तरुणाः धनं कस्मिन् वचने अस्ति बहुवचने इति अस्ति। वदतु आदौ। बहुवचने चेत् अस्ति महोदय। वदतु इदानीं। हा। तरुणाः तरुणाः धनं सम्पादयन्तः उत्तमम् आनन्दम् अनुभवन्ति। उत्तमं। तरुणाः धनं सम्पादयन्तः आनन्दम् अनुभवन्ति। आम्, धन्यवादः। उत्तमम्। रमा भगिनी स्वागतं। कथमस्ति भगिनी? सम्यक् अस्मि। बहुकालं व्यतीतः। अध्यापकाः पाठं बोधयन्ति, प्रश्नं पृच्छन्ति। कृपया प्रयत्नं करोतु। अध्यापकाः पाठं बोधयन्तः आगे प्रश्नं पृच्छन्ति। उत्तमम्। तर्हि वयं किं ज्ञातवन्तः? आदौ शत्रुप्रत्ययस्य योजनं कदा भवति? वर्तमानकालिकत्वं प्रदर्शयति खलु। कर्तारं प्रदर्शयति। कर्तुः विशेषणत्वेन अस्य उपयोगः भवति। प्रथमा विभक्ति विहाय सर्वासु विभक्तिषु अस्य प्रयोगः विशेषणत्वेन भवति। इदानीं कश्चन रूपाणि अहं पृच्छामि, एकमेकं कृत्वा तस्य अभ्यासाय एव। तस्य यदा तस्य रूपं वक्तुं शक्नुवन्ति वा अवगच्छन्ति चेत् कृपया वदेयुः। करोति इति लट् लकारे प्रथम पुरुष एकवचन। तस्य वदामि। कामिनी भगिनी मत् अपि बुद्धिमानः विदुषी अस्ति। तथापि वदतु। आरम्भमेव करोतु। भवती एव करोतु। कुर्वन्, कुर्वन्तौ, कुर्वन्तः, कुर्वन्तं, कुर्वन्तौ, कुर्वतः। सप्तसु विभक्तिषु नास्ति आवश्यकता, एकमेव। प्रथमा विभक्तौ एव। कुर्वन्, कुर्वन्तौ, कुर्वन्तः। उत्तमं, धन्यवादः। अलं शृणोति का प्रयत्नं करोति? शृणोति। वदामि। का वदति? पद्मप्रिया। भुवनेश्वरी भगिनी आदौ। शृण्वन्, शृण्वन्तौ, शृण्वन्तः। उत्तमं। शृण्वन्, शृण्वन्तौ, शृण्वन्तः। उषा भगिनी चिनोति। पुनः एकवारं चिन्वन्, चिन्वन्तौ, चिन्वन्तः। उत्तमं। चिन्वन्, चिन्वन्तौ, चिन्वन्तः। उत्तमं, धन्यवादः। शक्नोति। पद्मप्रिया भगिनी शक्नोति। शक्नुवन्तौ, शक्नुवन्तः। शक्नुवन्, शक्नुवन्तौ, शक्नुवन्तः। उत्तमम्। अनुभगिनी प्राप्नोति। प्राप्नुवन्, प्राप्नुवन्तः, प्राप्नुवन्, प्राप्नुवन्तौ, प्राप्नुवन्तः। उत्तमं। क्रीणाति। ज्योत्स्ना भगिनी क्रीणाति। क्रीणन्, क्रीणन्तौ। अनुभगिनी मा वदतु मध्ये। सा प्रयत्नं करोति खलु। क्रीणाति, क्रीणन्, क्रीण्वन्तौ, क्रीण्वन्तः। क्रीणन्, क्रीणन्तौ, क्रीणन्तौ, क्रीणन्तः। उत्तमं। क्रीणन्, क्रीणन्तौ, क्रीडन्तः। नटराजन महोदय स्वागतं। कथमस्ति भवान्? आं सम्यक् अस्मि। भवान् कथमस्ति? सम्यक् एव। भागं वोढुम् इच्छति वा? आम् महोदय। गृह्णाति। गृह्णन्, गृह्णन्तौ, गृह्णन्तः। उत्तमं। गृह्णन्, गृह्णन्तौ, गृह्णन्तः। जानाति।
सविता भगिनी जानाति जानन् जानन्तौ जानन्ति उत्तम जानन् जानन्तौ जानन्तः उत्तम कास किमर्थम् एतादृशं बध्नाति बध्नाति केनापि हस्तम् उन्नितं किं गोदा हाँ गोदा भगिनी वदतु बध्नाति बध्नन् बध्नन्तौ बध्नन्तः बध्नन् बध्नन्तौ बध्नन्तः उत्तमम् मथनाति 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 हाँ वदतु मध्नाति मथनाति मथ्नन् मथ्नन्तौ मथ्नन्तः उत्तमं मथ्नन् What's the meaning of madhnati? Churn, no? to churn Churn. Okay. इदानीं वाक्यद्वयं तयोः योगं करणीयं खलु बालः कार्यं करोति गायति बालः कार्यं कुर्वन् गायति बहुवचने अपि करणीयं बालाः कार्यं कुर्वन्तः गायन्ति अवगच्छन्ति कथं करणीयमिति आदौ एकवचने यथा मूलवाक्यमस्ति तद्वदेव अनन्तरं बहुवचने एव तस्य प्रयोगः करणीयः बालः कार्यं करोति गायति बालः कार्यं कुर्वन् गायति बालाः कार्यं कुर्वन्तः गायन्ति इति इदानीं चित्रकारः गीतं शृणोति चित्रं लिखति चित्रकारः गीतं शृणोति चित्रं लिखति चित्रकारः गीतं कामिनी भगिनी भवती न वदतु सर्वेभ्यः अवसरं ददातु कृपया अहं वदामि कः वक्तुम् इच्छति वा अत्र अहं वदामि वा महोदय सत्या भगिनी स्वागतं वदतु नमो नमः महोदय नमो नमः एकवारं वाक्यं वदतु महोदय चित्रकारः गीतं शृणोति चित्रं लिखति चित्रकारः गीतं शृण्वन् चित्रं लिखति उत्तमं धन्यवादः लिखति उत्तमं लेखकः प्रशस्तिं प्राप्नोति गतदिनानि बहुवचनमपि प्रयत्नं करोमि करोतु चित्रकाराः गीतं शृण्वन्तः चित्रं लिखन्ति उत्तमं धन्यवादः लेखकः प्रशस्तिं प्राप्नोति गतदिनानि स्मरति लेखकः प्रशस्तिं प्राप्नोति गतदिनानि स्मरति कः वदति रजनी भगिनी वदतु लेखकः प्रशस्तिं प्राप्नुवन् कतिदिनानि स्मरति बहुवचने लेखकाः प्रशस्तिं प्राप्नुवन्तः कतिदिनानि स्मरन्ति उत्तमं छात्रः पुस्तकं क्रीणाति बहुकालं यापयति छात्रः पुस्तकं क्रीणाति बहुकालं यापयति पद्माप्रिया भगिनी वदतु छात्रः पुस्तकं क्रीणन् बहुकालं यापयति छात्राः पुस्तकं क्रीणन्ति बहुकालं यापयन्ति पुनः एकवारं छात्राः पुस्तकं क्रीणन्तः बहुकालं यापयन्ति उत्तमं पुनः नूतन प्रश्नः एतत् वाक्यस्य अर्थम् एकवारं वदतु महोदय यापयन्ति छात्राः पुस्तकं क्रीडन्तः
बहुकालं यापयन्तः इत्युक्ते To waste. He takes too much time in buying books. ओ सः उत्तरं जानाति अपि न वदति. सः उत्तरं जानाति अपि न वदति. सीमा भगिनी. He is knowing the answer, but still he doesn't speak. सीमा भगिनी. हाँ, न श्रूयते भगिनी. अन्य कोऽपि श्रोतुं शक्नुवन्ति वा? अहं न श्रोतुं शक्नोमि. किमपि न श्रूयते भगिनी. न शृणोमि. सीमा भगिनी पुनः एकवारं वदतु. अस्तु, अन्य कोऽपि प्रयत्नं करोतु कृपया. अनु भगिनी वदतु. सेण्टेन्स्. सः उत्तरं जानाति अपि न वदति. सः उत्तरं जानन् अपि न वदति. ते उत्तरं जानन्तः अपि न वदन्ति. अनन्तरं दास्यामि अवसरं. अस्माभिः न श्रुतं भगिनी, भगिन्याः ध्वनिः. हाँ, महोदय पुनः वदतु. अनु भगिनी. सः उत्तरं जानन् अपि न वदति. ते उत्तरं जानन्तः अपि न वदन्ति. उत्तमं. जानन् अधिकम् अपि का संधि भवेत् तत्र? जानन्यपि. गमुडागमसन्धि. जानन्नपि. उत्तमं. गमुडागमसन्धि जानन्नपि. महोदय सः इति स्त्रीलिङ्गं सा इति भवति. सा अपि चेत् जानन्ति इति वा? जानन्ति इति भवेत्. जानन्ति. सा उत्तरं जानन्ति न वदति. ओके, धन्यवादः. जानाति आसीत् सा. अहम् आगच्छामि. पिता पुत्रं गृहीतवान्, यानम् आरूढवान्. पिता पुत्रं गृहीतवान्, यानम् आरूढवान्. श्रूयते महोदय? हाँ, इदानीं भवती प्रयत्नं करोतु. सीमा भगिनी. पिता पुत्रं गृह्णन् यानम् आरूढवान्. पितरः पुत्रं गृह्णन्तः यानम् आरूढवन्तः. उत्तमं. गृह्णन्तः. धन्यवादः. उत्तमम्. अन्यत् योधः अश्वं बद्धवान्, शत्रुं दृष्टवान्. योधः अश्वं बद्धवान्, शत्रुं दृष्टवान्. अस्य प्रयोगः कथं कुर्मः? वा बध्नाति इति वयं वक्तुं शक्नुमः. बद्धवान् न, बध्नाति. बध्नन्. हाँ. सविता भगिनी प्रयत्नं करोति वा? योधः अश्वं बध्नन्. सर वाक्यं किं? योधः अश्वं बध्नन्ति, शत्रुं दृष्टवान्. योधः अश्वं बध्नन्, शत्रुं दृष्टवान्. बहुवचने? योधाः अश्वान् बध्नन्तः शत्रून् दृष्टवन्तः. उत्तमं. दृष्टवन्तः. उत्तमम्. इदानीं कश्चित् विशिष्टधातुनः धातोः रूपाणि वयं जानीमः. Sir, I have a doubt. Can I ask now or later? Yeah. Vadatu. See, now this drishtavan, it is in the sense of the past tense, isn't it? No. Pashyanti, not drishtavan. Pashyanti. No. That's why I but changed. it is in the. Yeah. Okay. Yodaha ashvam. No. Pashyantu. Yodaha ashvam badhnati drashtum shatrum drashtavan. So while he was tying up the horse,
he saw the enemy. Yeah, So so at the that's what. kriya, that's what I had taught you in the beginning. So when the second kriya is happening, the first kriya should be continuing. Okay, either of the kriya, whatever you want to specify that particular kriya. So we can use the tying up as a kriya, which is a continuous kriya, and that pashyanti iti kriya, which is also a continuous kriya. So it is our choice. What should we prefer? No, So- my doubt was, see, he is tying and he saw. So can that seeing be in the past tense, or that also has to be in the Yes, present so- tense? No, that particularly the tying prakriya was happening at the time when he saw the horse. In that sense. Ah, yeah, that is it. Yeah. Right? So here we can use, and the first I already explained that it is not necessary that it is happening right now. It should happen at that time when the another kriya was happening. Okay, So simultaneously it should have yes, happened. exactly. There are two kriyas. So balakah gacchati patati. Right? So balakah gacchan patati. So while he was going, he fell down. Patitavan api bhavitum arhati atra. So Okay, when he now was when we are going, he using fell down. patitavan, no, this thing is, I have seen the usage of patitavan. Can we use the lakara apatat also there? Nishchayana. Why not? Okay, okay. Okay, thank you. अस्तु शत्रन्तानां प्रयोगः मनसि अस्ति इति जानामि मन्ये वा पुनः शत्रन्तानाम् एव कुर्मः वा अत्र अद्य आवश्यकता वर्तते वा शानच् आरम्भं करोमि महोदय अच्छा स्त्रीलिङ्गस्य अपि वयं कुर्मः किञ्चित् कुर्मः अस्तु અને વિશિષ્ટ રૂપો પણ બાકી છે ને આપણે કે અમુકમાં પેલું ન નો ઉપયોગ નથી થતો. હા એ કરું છું પણ એમાં પછી આખો ક્લાસ જશે. अस्तु अस्य प्रयोगः कथं करणीयः यथा मया पूर्वम् उक्तं यथा भगिन्या उक्तमस्ति रोदिति वा विशिष्टधातवः सन्ति तस्य उपयोगः कथं करणीयः रोदिति इति लट् लकारे प्रथम पुरुष एकवचन रोदिति रुदितः रुदन्ति इति रूपं रुदन्ति इति वयं स्वीकुर्मः अनन्तरं रुदन् इति रुदन् रुदन्तौ रुदन्तः इति रूपाणि भवति. So we have to Rakshita Megha Bhagini कृपया म्यूट् भवन्तु. So there are some dhatus which are not following the same pattern. Right? So braviti, brewing vaktayam vachi, brewing dhatu. So braviti, this is an ubhayapadi dhatu. Braviti, brutaha, bruvanti. This is how it happens in the lat laka. Braviti, bruvanti. We have to see the lat lakar pratham purush bahuvachan. Bruvanti. So the rupam will be bruvat, will be the pratipadikam. Bruvan, bruvantau, bruvantaha. Bruvan, bruvantau, bruvantaha. Dadati. कोऽपि वक्तुं शक्नुवन्ति वा ददाति ददत् ददतौ ददतः ददत् उत्तमं ददत् ददतौ ददतः उत्तमं बिभेति आदौ लट् लकारस्य रूपं वक्तव्यं वदतु लट् लकारे प्रथम पुरुषे रूपाणि कथं भवन्ति इति वदतु बिभेति बिभेति बिभीतः बिभ्यति उत्तमं भगिनी मा वदतु सर्वेभ्यः अवसरं अवसर कब आएगा फिर आपको अवसर की जरूरत नहीं है आप तो मेरी शिक्षक हैं आप क्यों ददाति दत्तः ददति इति रूपाणि भवन्ति
अतः ददत् इति प्रातिपदिकम्। तर्हि पुल्लिङ्गे अपि ददत् भवेत्। ददत्, ददतौ, ददतः इति। सो बिभेति, यथा भगिनिना उक्तं बिभेति, अस्य रूपाणि वदतु कोऽपि। अहं वदामि हाँ महोदय। सविता, हाँ वदतु सविता भगिनी। बिभ्यत्, बिभ्यतौ, बिभ्यतः। बिभ्यत्, बिभ्यतौ, बिभ्यतः। उत्तमम्। बिभ्यत्। जुहोति, जुहोति, पद्मप्रिया भगिनी वदति वा? जुहोति, जुहतौ, जुहतः, जुह्वत्, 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 जुह्वतौ, जुह्वतः। उत्तमम्। यदा बहुवचने नकार नास्ति ततः शत्रुप्रत्ययान्त शब्दे अपि नकार न भवति। पठन्ति तर्हि पठन् इति शब्दः भवति, परन्तु ददाति अस्मिन् ददन्ति इति नास्ति, ददति एव अस्ति चेत् अत्रापि नकारः न भवति। ददत्, ददतौ, ददतः। ददत्, ददतौ, ददतः। इदानीं स्त्रीलिङ्गे रूपाणि कथं भवन्ति इति वयं जानीमः। कश्चन अभ्यासः। इतः प्रथम, हाँ वदतु अन्नपूर्णा भगिनी, स्वागतम्। नमस्ते महोदय। महोदय कृपया एकवारं पुनः ददाति शत्रुरूपान्तं कथं भवति वदतु। ददत्, ददतौ, ददतः। पुल्लिङ्ग शब्दे अपि ददत् इति प्रातिपदिकं भवति। यस्मिन् धातोः, यस्मिन् धातुरूपाणि यदा अन्ते बहुवचने नकार न श्रूयते तेभ्यः धातुभ्यः शत्रुप्रत्ययस्य अपि नकार न भवति। ददन्ति इति रूपं न भवेत्। यदा पश्यन्ति भवति, परन्तु अत्र पश्यन्ति इति रूपं ददन्ति इति नास्ति खलु, ददति। तावदेव एव अस्माकं शत्रान्तानां रूपाणि अपि भवन्ति। स्त्रीलिङ्गे रूपाणि कथं ज्ञातव्यानि इति अहं वदामि। स्त्रीलिङ्गे रूपं कथं भवति? आदौ वयं प्रथम पुरुष एकवचनं रूपं स्वीकुर्मः। लट् लकारे प्रथम पुरुष एकवचनं। पठति इति वयं पठ धातु स्वीकुर्मः। पठति, पठतः, पठन्ति। ति पूर्वं, यदा ति इति प्रत्ययः अस्ति खलु, ति पूर्वं किम् अस्ति? अकार विद्यते, ह्रस्व अकार। पठ, अ, त, अ and ति। येभ्यः धातुभ्यः प्रत्ययस्य पूर्वं ह्रस्व अकार अस्ति चेत् तत्र नकारः भवति। स्त्रीलिङ्गे अत्र पठन् शब्द पुल्लिङ्गे भवति, परन्तु स्त्रीलिङ्गे अस्य पठन्ति दीर्घ इकारान्त शब्द भवति। पठन् इति बहुरूपं पुल्लिङ्ग शब्द, परन्तु पठन्ति इति दीर्घ इकारान्त नदी शब्दवत् रूपं चलति। सो पठन्ति बालिका, गायन्ति नर्तकी, एतादृशानि रूपाणि भवन्ति। अवगच्छन्ति वा न वा? महोदय दीर्घ न दीर्घ अन्ति। दीर्घ, आम् दीर्घ एव, दीर्घ नदी शब्दवत्। आम् महोदय। द्विवचने कथम् अस्ति? कस्मिन् रूपे भवति भगिनी? नदी, नदी, नद्यौ, नद्यः, तावदेव, तद्वदेव भवति। अच्छा। इदानीं स्त्रीलिङ्गे यदा ध्यानेन शृण्वन्तु, पुनः एकवारं वदामि। यदा प्रथम पुरुष एकवचन लट् लकारे नकारः श्रूयते, अकारः श्रूयते, ति पूर्वं
यथा प्रत्ययस्य योजनस्य पूर्वम् अकार अस्ति ह्रस्व, तेभ्यः रूपेभ्यः स्त्रीलिङ्गे नकारस्य आगमः भवति वा नकारस्य प्रातिपदिकमेव भवति। यथा पठत् इति पठ इति धातोः पठति इति रूपम् अस्ति, पठति इति अस्ति, अकार ति पूर्वं ह्रस्व अकार अस्ति। अत्र स्त्रीलिङ्गे पठन्ति इति दीर्घ इकारान्त रूपं भवति, नकारस्य आगमः भवति। पठन्ति, लिखन्ति, नृत्यन्ति, चोरयन्ति, तिष्ठन्ति, एतानि सर्वाणि रूपाणि स्त्रीलिङ्गे भवन्ति, परन्तु दीर्घ इकारान्त। परन्तु ये धातुभ्यः प्रथम पुरुषे ह्रस्व अकार नास्ति, यदा करोति तत्र ओकार अस्ति, ति पूर्वम् ओकार अस्ति, तत्र नकारस्य आगमः न भवति। करोति, कुर्वति, कुर्वती, कुर्वत्यौ, कुर्वत्यः, रुदन्, रुदति, रोदिति, रुदितः, रुदति, तर्हि रुदति इति रूपं भवति। गृह्णन्, गृह्णन्ति, चिन्वन्, चिन्वति, अत्र नकारस्य उपयोगः नास्ति। गृह्णति, चिन्वति, ददति इति। अस्तु, अवगच्छति वा? एकवचने यदि तिङ् प्रत्ययस्य पूर्वम् अकारः अस्ति चेत् नकारः भवति। यदा पठति, पठन्ति शत्रान्तरूपं, पठन्ति अत्र दीर्घ इकारान्त पदम्। करोति, कुर्वति, रोदिति, रुदति, गृह्णाति, गृह्णति, चिनोति, चिन्वति, ददाति, ददति इति रूपाणि भवन्ति। अस्तु, अवगच्छन्ति वा? नदी सामान्य- शब्दवत् वा महोदय? आम्, नदी ददति, शब्दवत् एव। ददत्यौ, ददत्यः इत्युक्ते ददति, हाँ, ददति, ददत्यौ, ददत्यः। धन्यवादः। चलो, इदानीं पिबति अस्य स्त्रीप्रत्ययान्त रूपं वदतु। शत्रान्त स्त्रीलिङ्गे पिबति, पिबन्ति, पिबन्त्यः हाँ, महालक्ष्मी भगिनी जानाति, जानाति जानन्त्यो जानन्त्यः उत्तमं। वदति भुवनेश्वरी भगिनी, वदति, वदति क्षम्यतां वदत्यो महोदय, वदत्यः जानाति में तो और नहीं आएगा ना। कहाँ मैंने बोला जानती है, तो जानती ही बोला, जानती नहीं, अच्छा, जानती। जानति, जानत्यौ, जानत्यः। हाँ, जानती, जानत्यौ, जानत्यः। दूसरा कुछ बोला था क्या आपने? मैंने सुना नहीं फिर से ठीक से, कोई और पूछा था। अस्तु, वदति शत्रु पुल्लिंग वदति शब्द अपि वदत्यः हाँ, वदत्यः इति हाँ, वदन्ति, पुनः एकवारं। वदन्ति वदन्त्यौ वदन्त्यः उत्तमं। क्रीडति पद्मप्रिया भगिनी, क्रीडति। क्रीडन्ति, क्रीडन्त्यौ, क्रीडन्त्यः। उत्तमं। ज्योत्स्ना भगिनी, प्राप्नोति। आहा, अनु भगिनी, मनसि मनसि पदस्य अभ्यासं कुर्वन्तु। प्राप्नोति, प्राप्नुवन्ति, प्राप्नुवन्ति, प्राप्नुवन्त्यौ, प्राप्नुवन्त्यः। पुनः एकवारं प्राप्नोति इति अस्ति। प्राप्नो, अच्छा, there is no ऋस्वाकार। I will. प्राप्नुवति, प्राप्नुवति, प्राप्नुवत्यौ, प्राप्नुवत्यः। उत्तमं।
मालिनी वेंकटेशन् महोदय कृपया वदतु। ददाति। मालिनी वेंकटेशन् महोदय। अहं वदामि। आं महोदय। ददति हाँ। दत्यौ दत्यः। पुनः एकवारं। ददति ददति दत्यौ दत्यः। दत्यः कथं भवति? ददति इति ददति। प्रातिपदिकम् अस्ति। आम्। तस्य रूपाणि कथं भवेत्? ददति ददन्त्यौ ददन्त्यः। हाँ, नकारस्य आगम कुतः? ददति ददत्यौ ಖಂಡಿತ ಅಂತ ददत्यः। ಬೇರೆ ಗ್ರೂಪ್ ಮಾಡ್ತಿದ್ದಾರೆ ಬೇಕಾದ್ರೆ महोदय महोदय ददति पुनः एकवारं वदतु महोदय। ददति अकारं श्रूयते इति किल तत्र? अकार अस्ति खलु? अत्र नास्ति। ददाति इति लट् लकारे प्रथम पुरुष एकवचन। ददाति आकारान्त अस्ति खलु? आ इति श्रूयते अत्र। अतः नकारस्य आगमः न भवति। न भवति। अस्तु अस्तु। तर्हि ददति ददत्यौ ददत्यः। ददत्यः। अवगच्छन्ति वा? आम् आम् आम्। हा, अस्तु। अनन्तरं धन्यवादः महोदय। हा, कुप्यति। महोदय प्राप्नोति पुनः एकवारं वदतु। प्राप्नोति अत्र ओकार अस्ति खलु? ति पूर्वम् ओकार अस्ति। तर्हि नकारः न भवति। हाँ, प्राप्नुवती होगा ना। प्राप्नुवती प्राप्नुवत्यौ प्राप्नुवत्यः। यत्र यत्र लट् लकार प्रथम पुरुष एकवचने ह्रस्व अकार विहाय वर्णाः सन्ति तेषां स्त्रीलिङ्गे नकारः न भवति। तर्हि ददाति इति आकारान्त अस्ति खलु? दा प्रथम पुरुष एकवचने ददाति इति रूपं खलु? ददाति दत्तः ददति इति रूपाणि। तर्हि अत्र ति पूर्वं ह्रस्व अकार नास्ति, आ इति अस्ति चेत् अत्र नकारस्य आगमः न भवति। तो स्त्रीलिङ्गे रूपं कथं भवति? ददति इति रूपं। दीर्घ इकारान्त ददति ददत्यौ ददत्यः। And for प्राप्नोति? प्राप्नुवति प्राप्नुवत्यौ प्राप्नुवत्यः। महोदय बध्नाति बध्नति भवति बधति बध्नाति बध्नन् बध्नन् अस्ति खलु? बध्नन्ति बध्नति। हाँ, बध्नाति अत्र तो नकारस्य आगमः न भवति खलु? न भवति। हाँ, अत्र आकार इति श्रूयते, अत्र बध्नाति एव भवति। बध्नति नहीं होगा। बध्नति बध्नत्यौ बध्नति बध्नत्यौ बध्नत्यः। नहीं होगा, नहीं वही होगा जो आप बोल रही हैं। बध्नति बध्नत्यौ बध्नत्यः। तुरंत पकड़ लेती है मेरी गलती कहाँ पर है, इसीलिए तो मैं अपनी टीचर बोलता हूँ उनको। हाँ, बहुत सीखना है हमको आपसे। नहीं भाई, हम भी तो सीख ही रहे हैं आपसे। ब्रवीति ब्रूई वक्तायां वाची ब्रूई धातु ब्रवीति उभयपदी धातु अस्ति अत्र। ब्रवीति ब्रूतः ब्रुवन्ति इति रूपं। ब्रवीति कौन बोलेगा? मैं बोलूं? कामिनी भगिनी नहीं। हाँ, महालक्ष्मी भगिनी। भगिनी वदतु। ब्रवीति ब्रू धातु ब्रवीति अस्य स्त्रीलिंग रूपं कथं भवति? ब्रुवन्ति। म्यूट् करोमि इदानीं यदा वदति चेत्। वदतु। ब्रवीति ब्रवीति ब्रूतः ब्रुवन्ति। ब्रवीति में ती के पूर्व क्या है? ई इकार अस्ति खलु?
आम् महोदय अतः आम् हाँ तर्हि इकार अस्ति चेत् स्त्रीलिङ्गे नकारः न भवति। न भवति ब्रूवती इति रूपम्। उसमें महोदय ब्रूवत्यो ब्रूवत्यः इति भवत्या हाँ महोदय ब्रूवती ब्रूवत्यौ ब्रूवत्यो महोदय ब्रूवत्यः इसमें वो भी है ना एक हिंट वो भी है ना कि ये नकार का आगम रखना है या नहीं, वो एक वचन के प्रमाणे, और जो बनते हैं जो रूप स्त्रीलिंग के वो बहुवचन के बराबर होता है ना। नहीं ब्रुवंती हाँ आया हाँ तो हाँ उसमें हाँ ब्रुवती, तो से यो हम लोग भी को एक यही हिंट दे है ना, वो रूप तो बनते हैं जो बहुवचन के बहुवचन के बराबर। हिसाब से ही बनेंगे, लेकिन हाँ नकार का आगम होगा या नहीं होगा हाँ, वो वो एक एक वचन वचन के के रूपम बराबर। से हमको जानना है। ठीक है, जैसे भगिनी ने बताया, जैसे ब्रुवन ब्रूतः, हाँ ब्रवीति ब्रूतः ब्रुवंती, ये रूप है। अब जब हम स्त्रीलिंग में शत्रु प्रत्यांत करेंगे तो आगे में क्या है, ब्रवीति, ये है इकारांत है, तो यहाँ पर नकार का आगम नहीं करेंगे। तो यहाँ पर हम लोग को यदि नकार का आगम होता तो ब्रुवंती इति शब्द होता, लेकिन यदि नकार का आगम नहीं है तो ब्रुवती ऐसे शब्द होगा, ब्रुवती। ठीक है, अस्तु। बिभेति महोदय वदतु। स्नाति स्नाथ्यौ न श्रूयते, स्नाथ्यः न श्रूयते, न श्रूयते भगिनी, कृपया पुनः एकवारं। स्नाति करेक्ट् हाँ स्नाति अस्ति चेत् तत्र रूपं कथं भवति? स्नाति स्नाति हम्म, स्नात्यौ स्नात्यः हम्म, हम्म, स्नात्यौ स्नात्यः हम्म। ఇక్కడ आकार अस्ति आकार अस्ति चेत् स्नात्यो तत्र शत्रान्ते नकार न भवति खलु। अस्तु, बिभेति, बिभेति का वदति इदानीं? अहं वदामि बिभति बिभत्यौ बिभत्यः व्यति हाँ हाँ बिभ्यति, हा? बिभ्यति इति रूपं, बिभ्यति। बिभ्यति हम्म, बिभ्यति बिभ्यत्यौ बिभ्यत्यः हम्म। बिभ्यति बिभ्यत्यौ, बहुवचन देख के बनाना है। बिभ्यति जो बिभेति जो रूप है, लट लकार एक वचन, उसका प्रथम पुरुष में रूप कैसे होते हैं? बिभेति बिभितः बिभ्यति। तो बिभ्यति जो रूप है वही इसमें आपको यूज करना है। ठीक है, शृणोति, अनुभगिनी शृणोति, शृणोति शृण्वति शृण्वतौ शृण्वतः शृण्वति शृण्वत्यौ शृण्वतौ शृण्वत्यः। उत्तमम्। Sakti, how will the pulling Shatra Rupa be? इसमें शृण्वन् Oh, Snati. शृण्वति शृण्वन् No, शृण्वति, Snati. No, Snati. न श्रुतं, श्रोतुं शक्नोमि। स्नाति स्नाति में देखिए स्नांति करके है, ठीक है, आपको बहुवचन में अंति निकाल देना है। तो यदि आप बहुवचन में डायरेक्ट लेंगे तो स्नान शब्द होगा डायरेक्ट, और नहीं तो मेन प्रातिपदिकम आपका स्नात होगा। तो स्नान पुल्लिंग में कैसे होगा? स्नान स्नान पुल्लिंग स्नान्तौ में स्नान्तः, स्नान स्नान्तौ स्नान्तः। मध्ये मध्ये अहम् आङ्ग्लभाषायां वा हिन्दीभाषायां वदामि, यदा कोऽपि अवगन्तुं न शक्नोति चेत् कृपया पृच्छन्तु। अस्तु, अहं यस्यां भाषायां मां पृच्छ्यते तस्यां भाषायाम् एव प्रयत्नं करोमि, परन्तु अहं दक्षिणात्या भाषाया न जानामि, कृपया क्षामयन्तु। But I have a doubt.
हाँ वदतु. The snati, does it become snati, snatyau, snatyah? Yes. Snati, snatyau, snatyah. अस्तु. तर्हि स्त्रीलिङ्गस्य अभ्यासं कुर्मः, लघु अभ्यासः. तर्हि मनसि ध्यानेन सावधानेन तिष्ठन्ति. अस्तु. वाक्यानि योजितव्यानि. लक्ष्मीः गायति नृत्यति. लक्ष्मीः गायति नृत्यति. पद्मप्रिया भगिनी. लक्ष्मी गायन्ति नृत्यति. अहम् आह्वयामि, चिन्ता मास्तु. येन हस्ताः उन्नीतः अहं ताम् आह्वयामि. अस्तु. लक्ष्मीः गायन्ति नृत्यति. लक्ष्मीः गायन्ती नृत्यति. उत्तमं. लक्ष्मीः गायन्ति नृत्यति. सविता भगिनी. राधा कृष्णं पश्यति तुष्यति. राधा कृष्णं पश्यन्ति तुष्यति. उत्तमम्. उषा भगिनी. बाला रोदिति मातरम् आह्वयति. बाला रोदिति मातरम् आह्वयति. बाला रुदति मातरम् आह्वयति. उत्तमं. बाला रुदति मातरम् आह्वयति. अनन्तरं चारुलता उत्तरं स्मरति लिखति. चारुलता उत्तरं स्मरति लिखति. रमा भगिनी वदतु. चारुलता उत्तरं लिखति न. चारुलता उत्तरं स्मरन्ति लिखति. उत्तमं. धन्यवादः. माता धनं ददाति पृच्छति. माता धनं ददाति पृच्छति. अनु भगिनी. माता, what is the sentence? धनं ददाति पृच्छति. माता धनं ददति पृच्छति. माता धनं ददति पृच्छति. उत्तमं. ज्योत्स्ना भगिनी. दिव्या चिन्तयति खेदम् अनुभवति. दिव्या चिन्तयति खेदम् अनुभवति. कृपया लिखतु यदा विस्मरति चेत्. दिव्या चिन्तयति खेदम् अनुभवति. दिव्या चिन्तयति. कथं चिन्तयति? अस्य प्रथम पुरुष एकवचने कः रूपं किं रूपम् अस्ति? चिन्तयति, चिन्तयतः, चिन्तयन्ति. चिन्तयति अकार अस्ति खलु? सॉरी. दिव्या चिन्तयन्ति खेदम् अनुभवति. उत्तमं. दिव्या चिन्तयति खेदम् अनुभवति. सा फलानि चिनोति मृगं पश्यति. सा फलानि चिनोति मृगं पश्यति. रजनी भगिनी. फलानि चिनुति चिन्नुति चिन्वति. कामिनी भगिनी મારો મને તો આપો વારો તો આપો મને એવું ના તમને નથી આપવાનો. આ બધે બીજાને શીખવાડવાનું છે આપણે. चिन्वति चिन्वति અને પૂરે ખાદति. પુનઃ એકવારं वदतु. What was the sentence? ફલાની चिनोति અને मृगं पश्यति. मृगं पश्यति. ओके. राधा. सा फलानि चिन्वति आणि मृगं पश्यति. उत्तमम्. अस्तु. यशोदा कृष्णं बध्नाति
तर्जयति। यशोदा कृष्णं बध्नाति तर्जयति। खलु? काम् आह्वयामि? जवाहर महोदय स्वागतम्। जवाहर यशोदा महोदय कृष्णं बध्नति। एक निमिषं भगिनी, जवाहर महोदय वदति। नमस्ते महोदय। नमस्ते, यशोदा स्वागतम्। कृष्णं बध्नान्ति तर्जयति। पुनः एकवारं। यशोदा कृष्णं बध्नान्ति तर्जयति। न भवति। बध्नाति इति आकारान्त अस्ति। आ ति पूर्वम् आ अस्ति चेत् नकार न भवति। बध्नाति बध्नति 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 दर्शयति। यशोदा कृष्णं बध्नति तर्जयति। अस्तु। गौरी बिभेति वनं प्रविशति। गौरी बिभेति वनं प्रविशति। सत्या भगिनी। हाँ, सत्या भगिनी। महोदय, गौरी बिभ्यति वनं प्रविशति। उत्तमं। गौरी बिभ्यति वनं प्रविशति। उत्तमं। तर्हि सर्वेषु मनस्सु एताः प्रक्रियाः आगच्छति इति मन्ये। तर्हि शानच् प्रत्ययः वयम् आरम्भं कुर्मः वा न अस्य एव अभ्यासं कुर्मः? अर्धहोरा शेषः अस्ति। यदा इच्छति चेत् शानच आरम्भं करोमि, चिन्ता नास्ति। अस्तु अस्तु। दृश्यते? आम्। यथा पूर्वमुक्तं शानच् प्रत्ययः आत्मनेपदी धातुभ्यः भवति। ये धातवः आत्मनेपदी प्रत्ययः प्राप्नुवन्ति तेभ्यः अयं प्रत्ययः विधीयते। कथं? द्वित्राणि उदाहरणानि वयं पश्यामः। भक्तः वन्दमानः स्तोत्रं गायति। भक्तः नमस्कुर्वन् स्तोत्रं गायति। वन्दमानः नमस्कुर्वन् समानम् अर्थः, परन्तु धातुः भिन्नः। खलु? भक्तः वन्दमानः स्तोत्रं गायति। निर्धनः धनं लभमानः सन्तोषम् अनुभवति। लभमानः यदा वयं शत्रुन्तप्रयोगं कुर्मः चेत् प्राप्नुवन् सन्तोषम् अनुभवति। सो निर्धनः धनं लभमानः सन्तोषम् अनुभवति। चन्द्रः आकाशे प्रकाशमानः सर्वान् आनन्दयति। प्रकाशमानः चन्द्रः आकाशे सर्वान् आनन्दयति। So this always comes as a विशेषण विशेषयोः भावः। यत्र यत्र यस्य प्रयोगः भवति प्रथमा विभक्ति विहाय सर्वदा विशेषण विशेषयोः भाव एव प्रवर्तते। खलु? इदानीम् एकनिमिषम्। अस्तु। कथम् अत्रापि वाक्यद्वयं योक्तुं शक्नुमः। देवदत्तः कृष्णं वन्दते, देवदत्तः गच्छति। पुनः पश्यतु, वाक्यद्वयं वर्तमानकाले एव भवति। अत्र अस्ति कृष्णः कृष्णं वन्दमानः देवदत्तः गच्छति। अत्र पश्यतु, गन् इति धातु परस्मैपदी अस्ति, परन्तु वन्द इति धातु
आत्मनेपदी अस्ति। तत्र वन्द् धातुना सह वयम् अयं प्रत्ययः योजयामः। वन्दमानः कृष्णः अथवा कृष्णं वन्दमानः देवदत्तः गच्छति। So Devadatta, who is bowing down to Krishna and goes. Okay, understood? Devadatta Krishnam vandate. Devadatta gacchati. Vakyadvaya. Katham asya prayogha yojanam kurmaha. Krishnam vandamanaha Devadatta gacchati. So that vandamanaha becomes an adjective of the Devadatta. Kidrishaha Devadatta gacchati. Vandamanaha Devadatta gacchati. आकांक्षा क्रमेण यदा मनसि भवन्तः सर्वे अस्य प्रयोगः कुर्वन्ति चेत् सरलं भवति। कीदृशं कीदृशः कीदृशी वयं तर्हि यदा विशेषण विशेषयोः भावः प्रदर्शयितुं शक्नुवन्ति सर्वे। उदाहरणे पश्यामः। वन्दते वन्दमानः, लभते लभमानः, वीक्षते वीक्षमाणः, भाषते भाषमाणः, प्रकाशते प्रकाशमानः। परन्तु अन्यत्रपि पश्यतु। कुरुते कुर्वाणः, शेते शयानः, भुङ्क्ते भुञ्जानः, ब्रूते यथा मया पूर्वमुक्तं ब्रू धातु उभयपदी अस्ति, ब्रवीति अपि भवति, ब्रूते अपि भवति। ब्रूते ब्रुवाणः, मन्यते मन्वानः। रूपाणि पश्यन्तु खलु। अत्र मकारस्य आगमः भवति। यदा शत्रन्ते अस्माभिः किं दृष्टं? नकारस्य आगमः दृष्टं, परन्तु अत्र मकारस्य आगमः भवति पुल्लिङ्गे, यथा स्त्रीलिङ्गे समान सर्वत्र भवति। वन्दमानः, लभमानः, वीक्षमाणः, भाषमाणः, प्रकाशमानः। परन्तु कुर्वाणः, शयानः, भुञ्जानः, ब्रुवाणः, मन्वानः। कथं? यत्र पश्यन्तु प्रथम पुरुष एकवचने ह्रस्व अकार नास्ति। अस्माभिः शत्रान्ते किं दृष्टं? ति पूर्वं ह्रस्व अकार अस्ति। अत्रापि ते इति आत्मनेपदस्य प्रत्ययः। ते पूर्वं ह्रस्व अकारान्त नास्ति, ह्रस्व अकारः नास्ति। अतः अत्रापि आन इति भवति। यदा ह्रस्व अकारः अस्ति चेत् तत्र मान इति भवति, अतः मकारस्य आगमः भवति। अत्र वन्दते, वन्देते, वन्दन्ते समानरीत्या वयं कुर्मः। अन्ते यदत्र यत्र अन्ते अस्ति, अन्ते अस्मिन् अन्ते न ते इति वयं निष्कासयामः। वन्द इति अस्ति चेत् तत्र वन्दमानः भवति। अन्ते अस्ति चेत् मान भवति। यत्र अते अस्ति चेत् आन भवति खलु। अत्र वन्दते वन्दमानः, लभते लभमानः, वीक्षते वीक्षमाणः, भाषते भाषमाणः, प्रकाशते प्रकाशमानः। Can you say that in English also, please, once? Which one you want to? This Vandate became Vandamanaha because before te it is an akara. I'm gradually coming. I'm gradually coming to the subject. I just gave an overview. Okay. I am just coming back. Vandate Vandamanah parantu kurute kurvanah. Kutra man kutra an bhavet iti अस्माभिः द्रष्टव्यं खलु। अत्र पश्यतु। क्षम्यतां એટલે એક વચન પ્રમાણે નક્કી કરવાનું કે બહુવચન પ્રમાણે? હા, જ્યાં હું કહું છું બેન, તમને કહું છું. Let me finish. શાનચ કેભ્ય વિધીયતે. As I told you before, it is we don't have to just look
at the dhatu part and check which dhatu are Atmanepadi. We have also to see that those dhatavah which attracts Atmanepadi pratyaya, there also we can use shanach, right? So Vanda, we know it is an Atmanepadi dhatu. So Atmanepadi lat, Vanda plus shanach, Vanda manah, right? Now kru, it is Ubhayapadi dhatu. So Parasmepadi karoti, Atmanepadi kurute. Tari kru plus shanach, kurvanah. Now jayati, it just be ji iti jayati iti rupam bhavati. Samanya rupena jayati iti parasmepadi dhatu asti. परंतु यदा वि उपसर्ग भवति चेत तस्य जयते विजयते इति रूपं भवति. वि उपसर्गेण सह जी धातुः आत्मनेपदी प्रत्ययः प्राप्नोति. So this is a special point. We have to keep this in mind. जी धातु यदा वि उपसर्गेण सह आगच्छति तत्र परस्मैपदी न भवति, आत्मनेपदी प्रत्ययः भवति. तो विजयते इति भवति. तर्हि वि अस्मिन्नपि शानच् प्रत्ययः भवितुं शक्नोति. वि जी शानच् विजयमान, विजयमान. नाउ णिच् प्रत्यया येभ्यः युज्यन्ते उभयपदिनः ते धातवः भवन्ति. अतः पठनिच् पाठयते, पाठयति उभौ अपि भवति. तो पाठयमानः अथ शत्रन्ता भी भवन्ति, शानजन्ता भी भवन्ति. Now special dhatu which as a point I just taken. So this is a young dhatu, sanadi pratyayanta dhatu. So it is a special dhatu in a special condition. Bhu parasmepadi dhatu asti, tatra young pratyaya jate sati tasya lat lakare bo bhuyate atmanepadi pratyaya bhavati. So this is a particular pratyaya. We don't come across this usage, but still it is there. So I thought it is better to share with you. So what is the meaning? Meaning? Meaning agachan. Chinta mast. Let me complete, please. Young dhatu. Ek minute. Forget. Okay. Now. Kyang pratyaya. So these are all sanadi pratyaya giving special meaning to a nama padam. Right? Shena iva acharati. For that sense, we can use shena plus kyang pratyaya and atmanepadi pratyaya. So these are all sanadi pratyaya. Shena iva acharit. So see me behaving like someone. Like kukkurena iva acharati. So to kukkurayate iti shabdam asti. शब्दायते इति शब्दमस्ति. शब्द इति नामपदं तेन सह यदा वयं क्यङ् प्रत्यय योजयामः चेत् नूतन धातुः निर्माणं भवति. तेन इव वर्तते इति अस्य प्रयोगः. सो व्याघ्रेण इव वर्तते. तो व्याघ्रायते इति शब्दः भवति, धातुः भवति. सः व्याघ्रायते, सः श्येनायते, सः कुक्कुरायते. It's like that. Kukkurena iva vartate. ખબર ના પડી. એટલે શું કહેવાય? જેના જેવું એનું વર્તન હોય, જેના જેવું વર્તન હોય, આપણે કહીએ ને ભાઈ આ કૂતરા જેવો છે, આ ઘોડા જેવો છે. તો ગાય અને ઘોડો એ તો આપણે સુબંત છે, નામપદમ છે. એની સાથે આપણે જ્યારે ક્યંગ પ્રત્યય લગાવીએ છીએ તો એ ક્રિયાપદ બની જાય છે. બરાબર? સનાદિ પ્રત્યય, સનાદિ ધાતુ બની જાય છે. એને સનાદિ ધાતુના હિસાબે આત્મનેપદી પ્રત્યય એને લાગે છે. So શેન ઇવ આચરતિ શેનાયતે. તો શેનાયમાનઃ. શેન એટલે તો કૂતરો થાય? નહીં નહીં નહીં, મેં તમને બીજા એક્ઝામ્પલ આપ્યા. અચ્છા. શેનઃ અશ્વઃ, અશ્વાયતે, શેનાયતે, कुक्कुरायते, गर्दभायते, अप्सरायते. अप्सरायते अस्य प्रयोगः सुभाषिते अपि मया पूर्वं दृष्टं. 16 वर्षे प्राप्ते गर्दभी अपि अप्सरायते. So
So when the particular lady or a boy or a girl reaches 16th year, right? So even she is a, I'm sorry, I have to use the word, a donkey, like a donkey. She behaves herself as an apsara. So the most beautiful of the lot. So it is like apsarayate. Astu. Now kutra an, kutra man. यदि बहुवचन रूपे अन्ते अन्ते इति श्रूयते, वदन्ते वन्दन्ते, अत्र वन्द धातु अस्ति, वन्दते वन्देते वन्दन्ते, अन्ते, यत्र यत्र अन्ते इति बहुवचने श्रूयते तत्र मान भवति। वन्दते वन्दमानः, लभते लभमानः, युज्यते युज्यन्ते युध्यमानः, प्रार्थयते प्रार्थयन्ते प्रार्थयमानः, मन्यते मन्येते मन्यन्ते मन्यमानः। रूपाणि मनसि स्थापयन्तु कृपया, तर्हि अवगन्तुं सरलं भवति। So when I say रूपाणि वन्द धातोः, रूपाणि आत्मनेपदी धातु, रूपाणि मनसि कुर्वन्तु कृपया। किम् उक्तवती भगिनी? अस्तु, अस्माकं गणे अस्य पठनाय वर्गः अपि अस्ति। तेजल भगिनी स्वीकरोति स्यात् इति मन्ये। कृपया योजयन्तु। सर्वत्र कुत्र कुत्र विभक्तीनां प्रयोगः, लकाराणां प्रयोगः कदा भवति, कथं करणीयम्, अस्य अभ्यासं भवति। अत्र पश्यन्तु, जानीते, अत्र बहुवचने जानते, तो जानानः, जानते जानानः, भुङ्क्ते भुङ्क्ते भुञ्जाते भुञ्जते इति रूपाणि। तर्हि भुञ्जानः, अत्र मान न भवति, अत्र भुङ्क्ते इति अस्ति। दत्ते ददाते ददते ददानः, अधीते अधीयाते अधीयते अधीयानः, शेते शयाते शेरते शयानः। अयं किञ्चित् विशिष्ट धातु अस्ति, मा पृच्छतु कथं रूपम् आगच्छति। शेते शयाते शेरते, तर्हि शयानः, शेते, अत्र पश्यन्तु, शेते शेरते, अते इति दृश्यते खलु, अते इति दृश्यते, तर्हि शयानः। अत्र कोऽपि संशयः अस्ति वा? ज्योत्स्ना भगिनी, संशयः कुत्रापि वर्तते? I didn't understand that janite first one. Janite is an atmanepadi ubhayapadi dhatu, janati and janite. So this is a bahuvachan rupam of janate, janite, janate, janate. For the bahuvachan rupam there is an ate and not ante. So wherever you find ate, you use an in place of man. Where you find ante in the bahuvachanam, you use man and not an. So in the next one, bhunkte, it is bhunjate. So bhunkte, bhunjate, bhunjate. Bhunjate is a bahuvachan rupam. Yes. So that ate, this is that it's not ante. Yeah. So there we replace that ate by anaha. So bhunjana. Bhunjana. And in the striling, shanacha, striling and pulling is very easy. For bhunjana, bhunjana and bhunjanam, there is no, very easy, right? Rama shabdavat
लता शब्दवत् फल शब्दवत्। जानाना जानानम् इति भवति। दत्ते ददते तदानः। अधीते अधीयाते अधीयते अधीयानः। शेते शयाते शेरते शयानः। अत्रापि अते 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 अस्ति। यत्र अते अस्ति चेत् अत्र आन भवति। साधारणरूपेण वयं किं कुर्मः? शत्रु वा शानच् प्रत्ययः, शानच् प्रत्ययस्य शकारस्य चकारस्य इ संज्ञा भवति, आन इति अवशिष्यते। परन्तु यत्र मकारस्य आगमः भवति तत्र मान भवति। यत्र यत्र मकारस्य आगमः न भवति तत्र तु आन एव अवशिष्यते। So the main word remains is ana. But in this case, where the Bahuvachan Rupam consists of a nakara, where that makarasya agama is happening in the shanach pratyaya. Vandante atra ante iti shruyate. So where is ante, there is an agama of ma, and that an becomes man. And where there is a no ante in the Bahuvachana, like Shayana, so Sherate va Dadate, in that case we use ana only and not mana. We don't use that makara agama. You still have doubts? Shall I repeat again? I understand. Anyone else have any doubt? It is clear. It is clear. Okay. So there are three types of. એટલે એમાં આન જે છે મૂળ ધાતુને લગાવવામાં આવે છે ને. હા, આન છે એ શિત પ્રત્યય છે, એટલે ગણના હિસાબે વિકરણ પણ લાગશે અને પછી પ્રત્યય લાગશે. બરોબર, એટલે સિંગ ધાતુ છે એટલે સિંગ વત્તા આન એટલે શયાન થયું. હા હા, સિંગ પછી એનો ગુણ થશે, ગુણાદેશ થશે, શયાન શે ઇતિ ભવતિ. શી નો શે થાય અને પછી જ્યારે તમે આન લગાવો તો અને આય આદેશ થાય, શયાતે, શયાન. But to get that makara there, is there any specific rule or something? नियमः? Yeah. जानामि, न जानामि, सूत्रं मया द्रष्टव्यम्. Okay. I'll find it out instead. Hello, sir. हाँ, वदतु. Shayana, how will it decline? Like Ram Shabda? Yes, yes. Shayanah, Shayanam, Shayanena. Shayanena, Ramena. Okay. No, Ramau, Ramaha, right? So Shayan, Shayanau, Shayanau, Shayanah, Shayanah. Shayanah, Shayanau, Shayanaha. Shayanaha, correct. Thank you so much. शयानं कृष्णं माता आह्वयति. शयानं कृष्णं, खलु? So in Pullinga, we take the takaranta form and there is no takaranta form. Not here, not here. Always... In Kshatri. Yes. So that will be takaranta for Pullinga and Nadi Shabdavat in Strilinga. Ti karanta, dirghikaranta shabda. And here in Shanach, we're going to take Ramaha and Rama and Phala shabda. महोदय मन्यते कथं मन्वानः भवति? मन्वानः कुत्र मया लिखितमस्ति वा अत्र? प्रथम स्लैड् मध्ये मन्वानः इति आसीत्. मन्यमानः, अत्र मन्यमानः अस्ति. मन्यन्ते इति अस्ति खलु? तर्हि मकारस्य आगमः भवति चेत् मन्यमानः. अस्तु महोदय. त्रिषु लिङ्गेषु भवति, सर्वासु सप्तसु विभक्तिषु अस्य प्रयोगः भवति खलु? वन्द प्लस शानच् वन्दमान, वन्दमानः देवदत्तः,
वंदमाना सीता वंदमानं मित्रम्। त्रिषु लिंगेषु अत्र कृ प्लस शानच् कुर्वाण, कुर्वाणः देवदत्तः, कुर्वाणा सीता, कुर्वाणं मित्रम्। पुल्लिंगे राम शब्दवत्, स्त्रीलिंगे सीता शब्दवत्, नपुंसकलिंगे फल शब्दवत्। अस्तु, इदानीं शानच् त्रिधा भवति। कर्तरि शानच्, कर्मणि शानच्, भावे शानच्। वयम् आदौ कर्तरि शानच्तः वयम् आरम्भं कुर्मः। कथम् अस्य प्रयोगः भवति? देवदत्तः पचति, पचते, देवदत्तः वदति। कार्यद्वयं भवति अत्र, पश्यन्तु। वाक्यद्वयं, क्रिया अपि द्वयं। तस्य योजनं कथं भवेत् इति वयं पश्यामः। देवदत्तः पचते, देवदत्तः वदति। पचमानः देवदत्तः वदति। कीदृशः देवदत्तः वदति? पचमानः देवदत्तः वदति। यो देवदत्तः, यः पचमानः अस्ति, सः वदति। In that meaning, so that देवदत्तः who is cooking was speaking, is speaking. अस्तु, now द्वितीया विभक्तौ कथमस्य प्रयोगः? देवदत्तः पचते, this is a common. तं माता पश्यति, पचमानं देवदत्तं माता पश्यति। राम शब्द, पचमानं देवदत्तं माता पश्यति। ध्यानेन पश्यन्तु सर्वे। देवदत्तः पचते, तेन सह माता तिष्ठति। पचमानेन देवदत्तेन सह माता तिष्ठति। सो अत्र विशेषण विशेषयोः भाव, सेम लिंग, सेम वचन एंड सेम विभक्ति। अस्तु, देवदत्तः पचते, तेन सह माता तिष्ठति। पचमानेन देवदत्तेन सह माता तिष्ठति। देवदत्तः पचते, तस्मै माता स्थालिकां ददाति। पचमानाय देवदत्ताय माता स्थालिकां ददाति। राम शब्दवत्, देवदत्ताय रामाय, पचमानाय देवदत्ताय माता स्थालिकां ददाति। वेरी इजी। इदानीं देवदत्तः पचते, तस्मात् माता चमसं स्वीकरोति। तर्हि पचमानात् देवदत्तात् माता चमसं स्वीकरोति। पचमानात् देवदत्तात् माता चमसं स्वीकरोति। पुनः षष्ठी, देवदत्तः पचते, महान् उत्साहः। पचमानस्य देवदत्तस्य महान् उत्साहः। देवदत्तः पचते, तस्मिन् माता स्निह्यति। पचमाने देवदत्ते माता स्निह्यति। पचमाने देवदत्ते माता स्निह्यति। सप्तमी, इदानीं देवदत्तः पचते, संबोधन। हे देवदत्त, किं तव हस्ते? हे पचमान देवदत्त, किं तव हस्ते? अस्तु, सर्वे अवगन्तुं शक्नुवन्ति इति मन्ये। महोदय, षष्ठी विभक्ति देवदत्तः पचते, महान् तस्य इति वक्तव्यं खलु महोदय? देवदत्तस्य महान् उत्साहः, पचमानस्य देवदत्तस्य महान् उत्साहः। तस्य महान् उत्साहः लेखितुं शक्नुमः वा देवदत्तस्य महान् उत्साहः। देवदत्तस्य महान् उत्साहः। अस्तु। So in the seventh vibhakti, what is the meaning of sniyati? क्या बोलते हैं? स्नेहं To love. Love. Affection.
देवदत्तः पचते, हे देवदत्त किं तव हस्ते, हे पचमान देवदत्त किं तव हस्ते। अस्तु, सर्वे अवगन्तुं शक्नुवन्ति खलु? कोऽपि संशयः नास्ति खलु? Translate पचमानाय देवदत्ताय माता स्थालिकां ददति. What is the meaning? पचमानाय बालिकाय वा देवदत्ताय ददाति। दा इति धातु अस्ति चेत् तत्र चतुर्थी विभक्ति भवेत् इति भवती जानाति खलु? तर्हि जैसे रामाय फलं ददाति, देवदत्ताय फलं ददाति, कीदृशाय कीदृशाय देवदत्ताय फलं ददाति वा स्थालिकां ददाति, पचमानाय देवदत्ताय। The Devadatta who is cooking, that Devadatta is being given the sthalika or the dish. Avagachati va? Now, here from the 2nd to 7th onwards, up to Sambodhana, all are Visheshana Visheshaya, right? Even in the Prathama, Ramah gachan asti, Ramah gacchati, right? Rama gacchati and gachan asti. So when we are using a gachan asti, kidrishaha Ramah asti, gachan Ramah asti. Always we can have a vibhakti, visheshana, visheshayo bhava. How is it is different from Tritiya, Chaturthi from Tritiya? Pachamanaya Devadattaya. Atra, this is a when we are giving something to someone, right? It is Tritiya is Karana, Kartru Karanayoho Tritiya. When we are using a Karana, so Devadattena saha, saha sakam sardham samipam, etena saha Tritiya vibhakti bhavati. So Devadattena saha mata gacchati. When you translate to English, the Tritiya and the Chaturthi, how it is different? So you first you have to understand where the 4th and 3rd is used, right? Tritiya and Chaturthi is used. I know you must be knowing that. Yeah. So when we are giving something to someone, so he is getting, the person who is receiving will get a Chaturthi vibhakti. Yeah. Right? Adha aham balakaya phalam dadami. So balakaya, the person who is receiving will get a 4th vibhakti. Yeah. Similarly, here Devadatta is receiving something from his mother. So, or in this, if I say it like that, Mata is giving something to Devadatta. Okay. So the Devadatta, being a recipient, gets a 4th vibhakti, Devadattaya. Now we are using a Pachamana. So as a Visheshana of Pachamana, we have to use that also in the 4th vibhakti. If there were many Ramas, so we have to use Bahuvachana also. If there are 2 Rama, we have to use Dvivachanam also. Okay, right? okay. So Pachamanaya Devadattaya. Kidrishaya Devadattaya Mata Sthalikam Dadati. Pachamanaya Devadattaya. Now, Saha Sakam Sardham Samam. Etena Etaihi Shabdaihi Saha Tritiya Vibhakti Bhavati. Ramena Saha Sita Gacchati. Tadrashameva. Kidrishena Devadattena Saha Mata Tishtati. Pachamanena Devadattena Saha Mata Tishtati. Right? Because we are combining 2 sentences. The Devadatta is Pachati. Because Mata is not confident that he will spoil the whatever the cooking he is doing. So she is standing there. Right? So Pachamanena Devadattena Saha Mata Tishtati. Astu? Okay, thank you. तर्हि वयम् अद्यत समापयामः. कक्षायाः समयः अपि जातः. धन्यवादः महोदय. धन्यवादः. कोऽपि संशयः अस्ति चेत् पृच्छन्तु. नमस्कारः. धन्यवादः. धन्यवादः महोदय. धन्यवादः महोदय. धन्यवादः. धन्यवाद महोदय. पुनर्मिलामः. धन्यवादः. धन्यवादः. शुभदिनम्.
धन्यवादः महोदय, शुभदिनं। धन्यवादः।